श्रीमान वेंकटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि प्रणतसुरकिरीटप्रान्तमन्दारमाला विगलितमकरन्दस्निग्धपादारविन्दः पशुपतिविधिपूज्य पद्मपत्रायताक्षः फणिपतिपुरनाथ पातु मां देवनाथः प्रणतसुरकिरीटप्रान्तमन्दारमाला विगलितमकरन्दस्निग्धपादारविन्दः पशुपतिविधिपूज्य पद्मपत्रायताक्षः फणिपतिपुरनाथ पातु मां देवनाथः देवादिनाथकमलापृतनेशपूर्वाम् दीप्तान्तरां बकुलभूषणनाथमुख्यैः रामानुजप्रभृतिभिः परिभूषिताग्रां गोप्त्रीं जगन्ति गुरुपङ्क्तिमहं प्रपद्ये दिव्ये दयाजलनिधौ दिविशन्नियन्तुः तीर्थं निदर्शितवतस्त्रिजगन्निषेव्यं प्राचकवीन् निगमसंहित सूनृतोक्तीन् प्राचेतसप्रभृतिकान् प्रणमाम्यवीक्ष्णं मातस्त्वमं भुर्गवासिनि किञ्चिदेतत् विज्ञाप्यते मयि कुरुष्व तथा प्रसादम् आकर्णयिष्यति यथा विबुधेश्वरस्ते प्रेयानसौ पृथुकजल्पितवन्मदुक्तिम् निर्विश्यमानविभवं निगमोत्तमाङ्गैः स्तोतुं क्षमं मम च देवपते भवन्तं गावः पिबन्तु घनशक्कलशाम्बुराशिं किं तेन तर्णकगणा स्तृणमाददानाः अज्ञातसीमकमनन्तगरुत्मदाद्यैः तं त्वां समाधिनियतैरभिसामि दृष्टम् तुष्टुशतो मम मनोरथसिद्धिदायी दासेषु सत्य इति धारय नामधेयं विष्ट्राणयन् मम विशेषविदाम् अनिन्द्याम् अन्तर्वतीं गिरमहीन्द्रपुराधिराज स्तव्यस्तव प्रिय इतीव तपोधनोक्तं स्तोतेति च त्वदभिधानम् अवन्द्यय त्वं संरक्षणीयममराधिपते त्वयैव दूरं प्रयातमपि दुस्थ्यजगाढबन्धम् आकृष्टवानसि भवान् अनुकम्पमानः सूत्रानुबद्धशकुनिक्रमतः स्वयं मां व्यामोहिता विविधभोगमरीचिकाभिः विश्रान्तिमद्यलभते विबुधैकनाथ गम्भीरपूर्णमधुरं मम धीर्भवन्तं ग्रीष्मे तटाकमिव शीतम् अनुप्रविष्टाः दिव्ये पदे जलनिधो निगमोत्तमाङ्गे स्वान्ते सतां सवितृमण्डलमध्यभागे ब्रह्माचले च बहुमानपदे मुनीनां व्यक्तिं तव त्रिदशनाथ वदन्ति नित्यां तीर्थैर्वृतं वृजिनदुर्गतिनाशनार्हैः शेषक्षमा विहगराज विरिञ्चजुष्टैः नादत्वया नदजनस्य भवौषधेन प्रख्यातमौषधगिरिं प्रणमन्ति देवाः स्वाधीनविश्वविभवं भगवन्विशेषात् त्वां देवनायकमुशन्ति परावरज्ञाः प्राय प्रदर्शयितु मे तदिति प्रतीमः त्वद्भक्तिभूषितधिया मिह देवभावं तत्त्वानि यानि चिदचित् प्रविभागवन्ति त्रय्यन्तवृद्धगणितानि सितासितानि दीव्यन्ति तान्यहि पुरन्दरधामनाथ दिव्याक्रभूषणतया तव विग्रहेऽस्मिन् भूषायुधैरधिगतं निजकान्तिहेतोः भुक्तं प्रियाभिरनिमेषविलोचनाभिः प्रत्यङ्गपूर्णशुषमासुभगं वपुस्ते दृष्ट्वा दृशौ विबुधनाथन तृप्यतो मे
वेदेषु निर्जरपदे निखिलेष्वधीतं व्यासादिभिर्बहुमतं तव सूक्तमग्र्यम् अङ्गान्यमूनि भवतः सुभगान्यदीते विश्वं विभोजनितवन्ति विरिञ्च पूर्वं देवेश्वरत्वमिग दर्शयितुं क्षमस्ते नादत्वयापि शिरसा विधृतकिरीटः एकीकृतद्युमनिबिम्बसहस्रदीप्तिः निर्मूलयन्मनसि मे निबिडं तमिस्रं मुग्धस्मिता मृतशुभेन मुखेन्धुना ते सङ्गम्य संसरण संज्वरव शान्तयेनः सम्पद्यते विबुधनाथ समाधियोग्या शर्वर्यसो कुटिलकुन्तलकान्तिरूपः बिम्बाधरं विकचपङ्कजलोचनं ते बिम्बाधरं विकचपङ्कजलोचनं ते लम्भालकं ललितकुण्डलदर्शनीयं कान्तं मुखं कनककैतककर्णपूरं स्वान्तं विभूषयति देवपते मदीयं लब्ध्वाधितो क्वचिदियं रजनीकरेण लक्ष्मीस्थिरासुरपते भवतो ललाटे यत्स्वेदबिन्दुकनिकोद्गतबुद्धबुद्बुधान्तः त्र्यक्षपुरासपुरुषो जनिशूलपाणिः लावण्यवर्षिणि ललाटतटे घनाभे बिभ्रत्तटिद्गुणविशेषमिवोर्ध्वपुण्ड्रं विश्वस्य निर्जरपते तमसावृतस्य मन्ये विभावयसि माङ्गलिकप्रदीपम् आहुस्तुतिं विबुधनायकतावकीनाम् आशागणप्रसवहेतुमदीतवेदाः आकर्णिते तदियमार्तरवे प्रजानाम् आशाप्रसादयितुमादिशति स्वयं त्वां कन्दर्पलाञ्चन तनुस्त्रिदशये त्रिदशैकनाथ कान्तिप्रवाहरुचिरे तव कर्णपाशे पुष्यत्यसो प्रतिमुखस्थितिदर्शनीया भूषामयी मकरिका विविधान् विहारान् नेतुं सरोजवसतिर्निजमाधिराज्यं नित्यं निशामयति देवपते भ्रुवौ ते एवं न चेदखिल जन्तु विमोहनार्हा किं मातृका भवति कामशरासनस्य आलक्षसत्त्वमतिवेलदयोतरङ्गम् अभ्यर्थिनाम् अभिमतप्रतिपादनार्हं स्निग्धायतं प्रतिमशालि सुपर्वनाथ दुग्धाम्बुधेरनुकरोति विलोचनं ते विश्वाभिरक्षणविकारकृतक्षणैस्ते वैमानिकाधिपविडम्बितमुग्धपद्मैः आमोदवाहिभिरनामयवाक्यगर्भैः आर्द्रीभवाम्यमृतवर्षनिभैरपाङ्गैः नित्योदितैर्निगमनिस् स्वशितैस्तवैषा नासा नभश्चरपते नयनाब्धिसेतुः आम्रेडितप्रियतमा मुखपद्मगन्धैः आश्वासिनी भवति सम्प्रति मुख्यतो मे आरुण्यपल्लवितयौवनपारिजातम् आवीरयोषिद् अनुभूतममर्त्यनाथ वंशेन शङ्कपतिना च निषेवितं ते बिम्बाधरं स्पृशति राघवती मतिर्मे पद्मालयावलय दत्त सुजातरेके त्वत्कान्तिमे चकितशङ्कनिभे मतिर्मे विस्मेरभावरुचिरा वनमालिकेव कण्ठे गुणी भवति देवपते त्वदीये आजानुलम्भीरलङ्कृते अलङ्कृतहेतिजालैः जागातराजिरुचिरैर्जितपारिजातैः चित्राङ्गतैस्त्रिदशपुङ्गवजातसङ्घा त्वद्बाहुभिर्मम दृढं परिरभ्यते दीः नीलाचलोदितनिशाकरभास्कराभे शान्ताहिते सुरपते तव शङ्खचक्रे प्राणेरमुष्य भजताम् अभयप्रदस्य प्रत्यायनं जगति भावयत स्वभूम्ना अक्षोभनीयकरुणाम्बुदि विद्रुमाभं
भक्तानुरञ्जनमर्त्यपते त्वदीयं नित्यापराधचकिते हृदये मदीये दत्ताभयं स्फुरति दक्षिणपाणिपद्मम्। दुर्दान्तदैत्यभिषिकक्षतपत्रभङ्गं वीरस्य ते विबुधनायकबाहुमध्यं श्रीवत्सकौस्तुभरमावनमालिकाङ्कं चिन्तानुभूय लभते चरितार्ततां नः। वर्णक्रमेण विबुदेशविचित्रिताङ्गी मेरप्रसूनसुभगा वनमालिकेयं हृद्या सुगन्धिरजगत्कमलामनीन्द्रा नित्या तव स्फुरति मूर्तिर्वद्वितीया आर्द्रं तमोमत नमास्ति ततारकं ते शुद्धं मनस्सु मनसा ममृतं दुहानं तत्तादृशं विबुधनाथ समृद्धकामं सर्गेष्विदं भवति चन्द्रमसां प्रसूतिः। विश्वं निगीर्य विबुधेश्वरजातकार्ष्यं मध्यं वलित्रय विभाव्य जगद्विभागम् आमोदिनाभिनळिनस्तविरिञ्चभङ्गं विरिञ्चभृङ्गम् आकल्पयत् युदरबन्ध इवाशयो मे नौ नाकौकसां प्रथमताम् अधिकुर्वते ते नाभिसरोजरजसां परिणामभेदाः आराधयद्भिरिहतैर्भवतः समीची वीरोचिता विबुधनायक इत्यभिख्या पीताम्बरेण परिवारवतिः सुजाता दास्ये निवेश्यति देवपते दृशौ मे विन्यस्तसव्यकरसङ्गमजायमान रोमाञ्चरं यकिरणारशना त्वदीया। स्त्रीरत्नकारणमुपात्ततृतीयवर्णम् दैत्येन्द्रवीरशयनं दयितोपधानं देवेश यौवनगजेन्द्रकराभिरामं ऊरीकरोति भवदूरयुगं मनो मे लावण्यपूरललितोर्ध्वपरिभ्रमाभं लक्ष्मीविकारमणिदर्पणबद्धसख्यं गोपाङ्गणेषु कृतसङ्क्रमणं त्ववै तत् जानुद्वयं सुरपते न जहाति चित्तं दूत्ये दुकूलहरणे व्रजसुन्दरीणां दैत्यानुधावनविधावपि लब्धसाध्यं कन्दर्पकाहलनिषङ्गकलाचिकाभं जङ्गायुगं जयति देवपते त्वदीयम्। पाषाणनिर्मिततपोधनधर्मदारं भस्मन्युपाहितनरेन्द्रकुमारभावं संवाहितं त्रिदशनाथरमामहीभ्यां सामान्यदैवतमुशन्ति पदं त्वदीयम्। आवर्जिताभिरनुषज्य विश निशांशुजालैः देवेश दिव्यपदपद्मदलायिताभिः अञ्जाभिलाषपरिलोलमिदं मदीयम् अङ्गीकृतं हृदयमङ्गुलिभिप्सयं ते पङ्काञ्जसो मम निहन्ति महत्तरङ्गैः। गङ्गाधिकां विदधति गरुडस्रवन्तीं नाकोकसां मणिकिरीटघनैरुपास्या नाथत्वदीयपदयोर्णकरत्नपङ्क्तिः वज्रध्वजाङ्कुशसुधाकलशादपत्रकल्पद्रुमां बुरहतोरणशङ्खचक्रैः। मस्त्यादिभिश्च विबुधेश्वरमण्डितं ते मान्यं पदं भवतु मौलिविभूषणं नः। चित्रं त्वदीयपदपद्मपरागयोगात् योगं विनापि युगपद्विलयं प्रयान्ति विश्वञ्चिनिर्जरपते शिरसि प्रजानां वेदस्वहस्तलिखितानि दुरक्षराणि। ये जन्मकोटिभिरुपार्जितशुद्धधर्माः तेषां भवच्छरणभक्तिरतीव योग्या तज्जीवितैस्त्रिदशनायकदुर्लभैस्तैः आत्मानमप्यकथय स्वयम् आत्मवन्तं निष्किञ्चन त्वदनिना विबुधेश येन न्यस्तस्वरक्षणभरस्तवपादपद्मे नानाविधप्रतितयोगविशेषधन्याः
नार्हन्ति तस्य शतकोटितमांसकक्ष्याम् आत्मापकाररसिकेन मयैव दत्तम् अन्यैरदार्यमधुना विबुधैकनाथ स्वीकृत्य स्वीकृत्य धारयितुमर्हसि मां त्वदीयं चोरोपनीत निजनूपुरवत् स्वपादे अज्ञानवारिधिमपाय दुरन्तरं माम् आज्ञाविभञ्जनमकिञ्चन सार्वभौमं विन्दन् भवान् विबुधनाथसमस्तवेदी किं नाम पात्रमपरं मनुते कृपायाः प्रह्लादगोकुलगजेन्द्रपरीक्षिताद्याः त्रातास्त्वया ननु विपत्तिषु तादृशीषु सर्वं तदेकमपरं मम रक्षणं ते सन्तोल्यतां त्रिदशनायक किं गरीयः वात्याशतैर्विषयरागतया विवृत्तैः व्याघूर्नमानमनसं विबुधाधिराज नित्योपतप्तमपि मां निजकर्मघर्मैः निर्वेशय स्वपदपद्ममधुप्रवाहं जय विबुधपते त्वं दर्शिताभीष्टदानः सहसरसिजवासा मेदिनीभ्यां वशाभ्यां नळवनमिव मृद्नन् पापराशिं नतानां गरुडसरिदनूपे गन्धहस्तीव दीव्यन् जय विबुधपते त्वं दर्शिताभीष्टदानः सहसरसिजवासा मेदिनीभ्यां वशाभ्यां नळवनमिव मृद्नन् पापराशिं नतानां गरुडसरिदनूपे गन्धहस्तीव दीव्यन् निरवधिगुणजातं नित्यनिर्दोषमाद्यं नरकमदनदक्षं नाकिनामेकनाथं विनतविषयसत्यं वेङ्कटेशकविस्त्वां श्रुतिपदमगत् मदिगच्छन् शोभते सत्यवादी निरवधिगुणजातं नित्यनिर्दोषमाद्यं नरकमदनदक्षं नाकिनामेकनाथं विनतविषयसत्यं वेङ्कटेशकविस्त्वां स्तुतिपदमधिगच्छन् शोभते सत्यवादी कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः श्रीमते निगमान्तमहादेशिकाय नमः।